കടലായി ശ്രീകൃഷ്ണ ഭഗവാന്റെ തിരുസന്നിധിയിൽ നിത്യപാരായണമായിട്ട് അവതരിപ്പിക്കുന്ന ശ്രീമദ് മഹാഭാഗവതം ഇന്ന് പഞ്ചമസ്കന്ധത്തിലെ 22-ാമത്തെ അധ്യായം. ഓം നമോ ഭഗവതേ വാസുദേവായ. ഓം ശ്രീകൃഷ്ണ പരമാത്മനേ നമഃ. ചന്ദ്രാദിഗ്രഹങ്ങളുടെ വർണ്ണനയാണ് ഈ അധ്യായത്തിൽ പരാമർശിക്കുന്നത്. ശ്രീമദ് മഹാഭാഗവത പ്രാർത്ഥനാ ശ്ലോകങ്ങൾ. ഓം നമോ ഭഗവതേ വാസുദേവായ. ഓം ശ്രീകൃഷ്ണ പരമാത്മനേ നമഃ. ഓം സംസാരസാഗരേ മഗ്നം ദീനം മാം കരുണാനിധേ കർമ്മഗ്രാഹഗൃഹീതാംഗം മാമുദ്ധര ഭവാർണവാത്. ശ്രീമദ്ഭാഗവതാഖ്യോയം പ്രത്യക്ഷ കൃഷ്ണ ഏവ he സ്വീകൃതോസി മയാ നാഥ മുക്ത്യർത്ഥം ഭവസാഗരേ. മനോരഥോ മദീയോയം സഫലഃ സർവദാ ത്വയാ നിർവിഘ്നേനൈവ കർത്തവ്യോ ദാസോഹം തവ കേശവ. ശുഗരൂപ പ്രബോധജ്ഞ സർവശാസ്ത്ര വിശാരദ ഏതദ് കഥാ പ്രകാശേന മദജ്ഞാനം വിനാശയ. ദേവദേവ ജഗന്നാഥ പുണ്യശ്രവണ കീർത്തന യദുത്തമോത്തമ ശ്ലോക നാരായണ നമോസ്തുതേ. ഭവേ ഭവേ യഥാ ഭക്തി പാദയോസ്തവ ജായതേ തദാ കുരുഷ്വ ദേവേശ നാദസ്തം നോ യത പ്രഭോ. നാമസങ്കീർത്തനം യസ്യ സർവപാപപ്രണാശനം പ്രണാമോ ദുഃഖശമന തം നമാമി ഹരിം പരം. തം നമാമി ഹരിം പരം. ഓം തത്സത്. ശ്രീമദ് മഹാഭാഗവത വന്ദന ശ്ലോകങ്ങൾ. ജന്മാദസ്യേതുന്മയാദിതരതച്ചാർത്തേശവിജ്ഞസ്വരാട് തേനേ ബ്രഹ്മഹൃദായാദികവയേ മുഹ്യന്തി യൽ സൂരയ. തേജോ വാരിമൃദാം യഥാ വിനിമയോ യത്ര ത്രിസർഗോ മൃഷാ. ദാമ്നാ സ്വേന സദാ നിരസ്തകുഹകം സത്യം പരം ധീമഹി. സത്യം പരം ധീമഹി. ധർമ്മപ്രോജിതകൈതവോത്ര പരമോ നിർമത്സരാണാം സദാം വേദ്യം വാസ്തവമത്ര വസ്തു ശിവദം താപത്രയോന്മൂലനം. ശ്രീമദ്ഭാഗവതേ മഹാമുനികൃതേ കിം വാ പരീരീശ്വര സദ്യോ ഹൃദ്യവരുത്തതേത്ര കൃതഭി ശുശ്രൂഷുവിത്തക്ഷണാത്. നിഗമകൽപതരോർഗളിതം ഫലം സുഖമുഖാദമൃതദ്രവസംയുതം പിബത ഭാഗവതം രസമാലയം മുഹുരഹോ രസികാ ഭുവി ഭാവുകാ. നാരായണം നമസ്കൃത്യ നരം ചൈവ നരോത്തമം ദേവീം സരസ്വതീം വ്യാസം തതോ ജയമുദീരയേത്. മുഖം കരോതി വാചാലം പങ്കും ലംഘയതേ ഗിരിം യൽകൃപാതമഹം വന്ദേ പരമാനന്ദമാധവം. പരമാനന്ദമാധവം. ഓം തത്സത്. ശ്രീമദ് മഹാഭാഗവതം നിത്യപാരായണം പഞ്ചമസ്കന്ധത്തിലെ 22-ാമത്തെ അധ്യായം. അത പഞ്ചമസ്കന്ധ ദ്വാവിംശതിതമോധ്യായഃ. രാജോവാച യഥേതദ് ഭഗവത ആതിഥ്യസ്യ മേരും ധ്രുവം ച പ്രദക്ഷിണേന പരിക്രാമദോ രാശീനാമഭിമുഖം പ്രചലിതം ചാപ്രദക്ഷിണം ഭഗവതോപവർണിതമമുഷ്യ വയം കഥമനു മീമഹീതി. സ ഹോവാച യഥാ കുലാലചക്രേണ ഭ്രമദാ സഹഭ്രമദാം തദാശ്രയാണാം പിപീലികാദീനാം ഗതിരന്യൈവ പ്രദേശാന്തരേഷു ഉപലഭ്യമാനത്വാദേവം നക്ഷത്രരാശിരുപലക്ഷിതേന കാലചക്രേണ ധ്രുവം മേരും ച പ്രദക്ഷിണേന പരിധാവതാ സഹ പരിധാവമാനാനാം തദാശ്രയാണാം സൂര്യാദീനാം ഗ്രഹാണാം ഗതിരന്യൈവ നക്ഷത്രാന്തരേ രാശ്യന്തരേ ചോപലഭ്യമാനത്വാത് സ ഏഷ ഭഗവാൻ ആദിപുരുഷ ഏവ സാക്ഷാൻ നാരായണോ ലോകാനാം സ്വസ്ഥയ ആത്മാനാം ത്രയീമയം കർമ്മവിശുദ്ധിനിമിത്തം കവിഭിരപി ച വേദേന വിജിജ്ഞാസ്യമാനോ. द्वादशधा विभज्य षट्सु वसन्तादृषु यथोपजोष मृदुगुणान् विदधति तथेदमिह पुरुषास्त्रय्या विद्यया वर्णाश्रमाचारानुपथा उच्चावचै कर्मभिराम्नातैर्योगविधानैश्च श्रद्धया यजन्तोऽञ्जसा श्रेयसमधिगच्छन्ति। अथ स एष आत्मा लोकानां द्यावापृथिव्योरन्तरेण नभोवलस्य कालचक्रगतो द्वादशमासान् भुङ्क्ते राशिसंज्ञान् संवत्सरावयवान् मासपक्षद्वयं दिवानक्तं चेति स्वपादषद्वयम् उपदिशन्ति। यावदा षष्ठमंशं भुञ्जीत स वै ऋतुरित्युपदिश्यते संवत्सरावयवाः। अथ च यावदार्धेन नभो वीथ्यां प्रचरति तं कालमयनमाचक्षते। ॐ श्रीकृष्णाय नमः। अथ च यावन्नभोमण्डलं सह द्यावापृथिव्योर्मण्डलाभ्यां कार्ष्णेन सह भुञ्जीत तं कालं संवत्सरं परिवत्सरम् इडावत्सरम् अनुवत्सरं वत्सरमिति भानोर्मान्द्यशैघ्रसमगतिभिः समामनन्ति। ॐ श्रीकृष्णाय नमः। नमो भगवते वासुदेवाय। एवं चन्दनमा अर्कगमस्तिभ्य उपरिष्टालक्ष्ययोजनद उपलभ्यमानो अर्कस्य संवत्सरभुक्तिं पक्षाभ्यां मासभुक्तिं स पादक्षाभ्यां दिनेनैव पक्षभुक्तिमग्रचारी द्रुतर गमनो भुङ्क्ते। अथ चापूर्यमाणाभिश्च कलाभिरममाणां क्षीयमाणाभिश्च कलाभिपितॄणाम् अहोरात्राणि पूर्वपक्षापरपक्षाभ्यां विदन्यान सर्वजीवनिवः प्राणो जीवश्चैकमेकं नक्षत्रं त्रिंशदा मूर्तैः भुङ्क्ते। य एष षोडशकलपुरुषो भगवन्मनोमयो अन्नमयो अमृतमयो देवप्रतिमनुष्यभूतं पशुपक्षिसरीसृपवीरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति। ॐ श्रीकृष्णाय नमः। ഒന്നും കൂടി तदुपरिष्टात् त्रिलक्षयोजनतो नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरयोजितानि सहाभिजिताष्टाविंशति। तदुपरिष्टादुशना द्विलक्षयोजनतो उपलभ्यते पुरतः पञ्चाशत्सहैव वाक्यस्य शैक्यमान्द्यसाम्याभिर्गतिभिरर्कवच्चरति लोकानां नित्यदानुकूल इव एव प्रायेण पश्यविस्तारेणानुमीयते स पुष्टिविष्टं बन्धहोपशमना। ॐ श्रीकृष्णाय नमः। ॐ श्रीकृष्णाय नमः। उशनसा बुधो व्याख्यातस्तदा उपरिष्टाद्विलक्षयोजनतो बुधा सोमसुत उपलभ्यमानप्रायेण शुभवृद्धियद्वार्काव्यतिरिच्येद्य तदादि वादाभ्रप्रायायानुवृत्त्याभिभयमाशंसते। अध ऊर्ध्वमाङ्गरा कोऽपि योजनलक्षद्वितय उपलभ्यमानस्त्रिभिः पक्षैरेकैकशो राशीन् द्वादशानुभुङ्क्ते यदि न वक्रेणाभिवर्तते प्रायेण शुभगृहोपशंसा तद उपरिष्टाद्विलक्षयोजनान्तरगतो भगवान् बृहस्पतिरेकैकस्मिन् राशौ परिवत्सरां चरति यदि न वक्रः स्यात् प्रायेणानुकूलो वा ब्रह्मकुलस्य तद उपरिष्टाद्योजनलक्षद्वयात् प्रदीयमान शनैश्वर एकैस्मिन् राशौ त्रिशंमासान् विलम्बमान सर्वानेवनुपजेति तावद्भिरनुवत्सरैः प्रायेण हि सर्वेषामशान्तिकरा। तद उत्तरस्य तद उत्तर ॐ श्रीकृष्णाय नमः। तद उत्तरस्मादृषय 11 लक्षयोजनान्तर उपलभ्यन्ते य एव लोकानां शमनुभावयन्तो भगवतो विष्णोर्यत् परमं पदं प्रदक्षिणं प्रक्रमन्ति। ॐ तत्सत्। इति श्रीमद्महाभागवते महापुराणे पारमहंस्यसंहितायां पञ्चमस्कन्धे ज्योतिश्चक्रवर्णेन 22तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णपरमात्मने नमः। ॐ तत्सत्।